श्रीकृष्णाय वयं नुमः। श्री सोमनाथ संस्कृत विश्वविद्यालयः अस्माकम् आदरणीयानां माननीयानां कुलपतिपादानां प्रोफेसर सुकांत कुमार सेनापति महोदयानां मार्गदर्शने अस्मिन् वर्षे संस्कृत दिवसम् उपलक्ष्य संस्कृत सप्ताहस्य समायोजनं कृतवान् अस्ति। श्री सोमनाथ संस्कृत विश्वविद्यालयस्य अध्यापकाः, विद्यार्थिनः, शोधार्थिनः संस्कृत संभाषणवर्गान् अपि प्रचालयिष्यन्ति। वेरावल नगरं संस्कृतमयं भवेत् इति लक्ष्यं स्वीकृत्य विश्वविद्यालयः प्रतिवर्षं संस्कृत संभाषण वर्गाणाम् आयोजनं करोति। अस्मिन् वर्षे अपि विविध स्थानेषु वेरावल नगरे संस्कृत वर्गाणाम् आयोजनं वर्तते। एवं च श्रावणी दिवसः, रक्षाबंधन दिवसः, संस्कृत दिवसः इति रूपेण आयोज्यते। तत्र संस्कृतोत्सवः अपि समाचर्यते। अस्मिन् वर्षे अपि विश्वविद्यालयस्य छात्राणां कृते एवं च नगरस्थितानां विद्यालयानां, महाविद्यालयानां छात्राणां च कृते विविधाः संस्कृतनिष्ठाः कार्यक्रमाः आयोजिताः सन्ति। संस्कृतभाषायां निहितः यः ज्ञानराशिः वर्तते सः सर्वेषां कृते सुलभः भवेत्। एवं च तं ज्ञानराशिमुपादाय वयम् अस्माकं जीवनमपि संस्कृतमयं सुसंस्कृतं कुर्मः इति भावनया विविधाः इमे कार्यक्रमाः भवन्ति। अधिकाधिकं वयम् एतेषां कार्यक्रमाणां लाभं गृहीत्वा संस्कृतस्य प्रचाराय, प्रसाराय, विकासाय अस्माकमपि योगदानं प्रयच्छामः। एवं च संस्कृतभाषायाः अस्माकं जीवने अधिकाधिकं प्रयोगः स्यात्। अस्माकं भारतीय सनातनसंस्कृतिः वर्तते, तत्र संस्कृतस्य महद् योगदानम् अस्ति। वेदानां, पुराणानां, स्मृतिग्रन्थानां, विशालस्य संस्कृतवाङ्मयस्य दर्शनग्रन्थानां, वेदाङ्गानां च महान् ज्ञानराशिः वर्तते। तस्य लाभग्रहणाय संस्कृतभाषायां प्रवेशः, संस्कृतभाषायाः परिचयः अत्यन्तम् उपकारकः वर्तते। संस्कृत सप्ताह माध्यमेन, संस्कृत दिवस माध्यमेन वयं संस्कृतनिष्ठाः भवामः इति वयं भावयामः। सर्वेषां कृते भूयो भूयः अभिनन्दनम्, अभिवादनं च।